कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीमद्भागवते प्रथमस्कन्धे अथ त्रयोदशोऽध्यायः। सुदुवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गाध्यास्तिनपुरं तया वाप्य विवित्सिता यावतः कृतवान् प्रश्नान् क्षत्याकौसारवाग्रतः जातकैर्भक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रा सहानुजः धृतराष्ट्रो योत्सुश्च सूता सारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्यास्य जामयः पाण्डोर्ज्ञातया ससुता श्रियः प्रत्युजगमो प्रहर्षेण प्राणं तन्वैवागतम् अभिसंयम्य विधिवत् परिस्वाङ्गाभिवादनै मुमुचु प्रेमवास्पौघं विरहोत्कण्ठकातरा राजा तमरयांश्चक्रे कृतासनपरिग्रहं तं भुक्तवन्तं वृश्यान्तमासीनं सुखमासने प्रस्यावनतो राजा प्रातेषां च शृण्वतां युधिष्ठिरुवाच अपि स्मरथ यो युष्मत्पक्षाया समेधितान् विपद्गणान् विषाग्नेया देमोर्चिता यत्समाकृता कया वृत्त्या वर्तितं वरश्चद्विचितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भगवांस्तीर्थभूता स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तास्थेन गदाभृता अपि नासुहृदस्तान् बान्धवा कृष्णदेवता दृष्टा श्रुत्वा यद्वा स्वपुर्यां सुखमावसते इत्युक्तो धर्मराजेन सर्वं तद् समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं नन्वप्रियं दुर्विसहं नृणां स्वयमुपस्थितं नावेदयत् सकरुणो दुःखितां द्रष्टुमक्षमा कञ्चित्कालमथावाप्सीत सकृतो देववत्सुखं भारदुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अबिभ्रदर्यसा दण्डं यथावदघकारिषु यावद्दधार शूद्रत्वं शापाद्वर्षशतं यमा युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भातृभिर्लोकपालाभिर्मुमुदे परयाश्रियम् एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रमामदविज्ञातः कालः परमदुस्तरा विदुरस्तद्विप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रिया न यस्येह कुतश्चित् प्रभो स एव भगवान् कालः सर्वेषां न समागतः येन चैवा विपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभातृसुहृदपुत्राः तास्ते विगतां वया आत्मा च जरयाग्रस्तः परगेहमुपाससमे अहो मयि यसी जन्तोर्जीविता सा यया भवान् भीमापवर्जितं पिण्डमादत्ते गृहपालवद् अग्निर्निर्शिष्टो दत्तश्च गरोदाराश्च दूषिता हृतं क्षेत्रं धनं येषां तत्तैरस्विकियत्तस्यापि तव देहोऽयं कृपणस्य जिजीविषो परैत्यनिक्षतु जीर्णो जरया वाससि इव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धना अविज्ञातगतिर्जहवात् स वै धीर उदाधृतः एया सुखात् परतो वेह जातनिर्वेद आत्मवान् इति कृत्वा हरिं गेहात् प्रवजदेश नरोत्तमा अथोदीचीं दिशां यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक्यप्रायशः कालः पुंसां गुणविकर्षणम् एवं राज्ञा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधितया जमीढ छित्त्वा स्वेषु स्नेहपाशादृढिम्नो निश्चक्रामा भातृसन्दर्शि सात्ताध्यापतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव शतसंप्रहारा अजातशत्रुकृतमैत्रो हुताग्निर्विप्रान् नत्वा तिलगो भूमिरुक्मये गृहं प्रविष्टो गुरुवन्दनाय न चापयस्यति पितरौ सौबलीं च तत्र सञ्जयमासीनं प्रप्रक्षोद्विग्नमानसा
गावल्गणे क्वपनास्ततो वृद्धो हीनश्च नेत्रयो अम्बा च हतपुत्रार्ता पितृभ्या क्व गतश्रुतै अपि मय्यकृतप्रज्ञे हतबन्धो सभार्यया आंससमानः समलं गङ्गायां दुःखितो बदद पितर्युपरते पाण्डौ सर्वान्ना सुहृदा शिशून् अरक्षतां व्यसनतः पितृभ्यो वा कथावितः सूतुवाच कृपया स्नेहवैक्लव्या सूतो विरहकर्षिता आत्मेश्वरक्षमाणो न प्रत्याहति पीडिता ब्रह्मज्याश्रूणिपाणिभ्यां विष्टाभ्यामानमात्मना अजातशत्रुं प्रत्युचे प्रभो पादावनुस्मरन् सञ्जय उवाच नाहं वेद व्यवसितं पित्रोर्वा कुलनन्दना गान्धार्या वा महाबाहो मुसितोऽस्मि महात्मवे अथा जगाम भगवान् नारदः स तुम्बुरुः प्रत्युत्थायाभिवाद्याय सानुजोऽभ्यर्चयन्निव युधिष्ठिरुवाच नाहं वेदगतिं पित्रोर्भगवान् क्व गताविता अम्बा वा हतपुत्रार्था क्व गता च तपस्विनी कर्णधारी वा पारे भगवान् पारदर्शिका अथावभासे भगवान् नारदो मुनिसत्तमा मा कञ्चन सुजो राजन् यदीश्वरवशं जगद्लोकासपाला यस्य मे वहन्ति बलिनी सुतुः संयुक्तानि भूतानि स एव वियुनक्ति च यथा गावो नासी प्रोतास्तन्यां बद्ध्वा सदामभि वाक्तन्त्यां नामभिर्बद्ध्वा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोगविगमाभिः इच्छया क्रीडितुः स्यातां तथैवेशेक्षया नृणां यन्मन्यसे ध्रुवं लोकमध्रुवं वा च चोभयं सर्वथा हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्याङ्गवैक्लव्यमज्ञानकृतमात्मना कथं त्वनाथा कृपणा वर्तेरस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यास्तु गोपा एत्सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानामपदानि च दुष्पदं फल्गूनि तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन्येकात्मात्मनां स्वदृक् अन्तरोऽनन्तरो भाति पश्यतं मायोरुधा सोऽयमद्य महाराज भगवान् भूतभावना कालरूपोऽवतीर्णोऽस्याम भवाय सुरद्विषां निष्पादितं देवकृत्यमवशेषं प्रतीक्षते तावद्यूमवेक्षध्वं भवेद् यावद्हीनेश्वरा धृतराष्ट्रा सभार्ता गान्धार्या च स्वभार्या दक्षिणेन हिमवत् ऋषीणामाश्रणं गता श्रोतदेवी सप्तभिर्या वै स्वरध्वनि सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्त्रोता प्रचक्षते स्नात्वानुशमनं तस्मिन् हुत्वा चाग्नेन्यथा विधि अभक्ष्य उपशान्तात्मा शयास्ते विगतैषणः जितासनो जितश्वासा प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्तरजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्राविलाप्यतं ब्रह्मणात्मानमाधारे घटाम्बरमिमाम्बरे ध्वस्तमायागुणोदर्को निरुद्ध करणाशयः निवर्तिताखिलाहारा आस्ते स्थाणुरिवाचलः तस्यायन्तरायो मयिवाभू सन्न्यस्ताखिलकर्मणा स वा अद्यतनाद्राजन् परता पञ्चमेहनि कलेवरं हस्यास्ति स्वं तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिस्थिता पतिं साध्वी तमग्निमनुवेक्ष्यति विदरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षशोकायुतस्तस्मात् गम्ता तीर्थनिसेवकः इत्युक्त्वाथारुहत्स्वर्गं नारदः स तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहान् शुचः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने त्रयोदशः। श्रीगोविन्दार्पणमस्तु।